નમસ્કાર બંધુઓ, હું છું અર્જુન માંડલિયા. આજે આપણે સંગઠન મંત્ર કઈ રીતે બોલાય તે આજે આપણે શીખીશું. ॐ सङ्गच्छध्वं संवदध्वं संवो मनांसि जानताम् देवाभागे यथा पूर्वे संजानाना उपासते समानो मन्त्रः समिति समानि समानं मनः सह चित्तमेषाम् समानं मन्त्रमभिमन्त्र एव समानेन वो हविषा जुहोमि समानेव आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वः सुसहासति ॐ शान्ति शान्ति शान्तिः।